संस्कृत ईपीजी पाठशालायामस्यां भवतां स्वागतम्। अहमस्मि डॉक्टर देशबंधुः। आग्रा नगरस्थ डॉक्टर भीमराव अम्बेडकर विश्वविद्यालयस्य संस्कृत विभागे सहायकाचार्य पदे कार्यं करोमि। संस्कृत ईपीजी पाठशालायामस्याम् अद्य ज्योतिषशास्त्रान्तर्गतं षड्वर्गनिरूपणं विषयमधिकृत्य व्याख्यानं करोमि। पाठ्यांशेऽस्मिन् राशिस्वरूपनिरूपणं, ग्रहस्वरूपनिरूपणं, नक्षत्रस्वरूपनिरूपणं, राशिनक्षत्रयोः सम्बन्धः, राशिग्रहाणां च सम्बन्धः, नवमांशज्ञानं, वर्गोत्तमनवमांशज्ञानं, द्वादशांशज्ञानं, द्रेशकाणज्ञानं, होराज्ञानं, सप्तमांशज्ञानं, त्रिशांशज्ञानम् इत्यादयः विषयाः प्रस्तूयन्ते। सर्वप्रथमं प्रस्तावना प्रस्तूयते। ज्योतिषशास्त्रस्य धाराः राश्यः एव वर्तन्ते। मेषादयो 12 राशयः भवन्ति। ग्रह एव राशीशाः कथिताः। ग्रहाणां सञ्चरणमार्गाः राशीनाम्ना 12 भागेषु विभक्ताः। यथा कालपुरुषस्य आत्मादिस्थानीयाः सूर्यादयः ग्रहाः सन्ति, तथैव कालपुरुषस्य अंगस्थानीयाः मेषादयः 12 राशयः भवन्ति। कालपुरुषस्य अंगस्थानीयाः मेषादयः 12 राशयः भवन्ति। कस्यापि मनुष्यस्य जन्मकाले चन्द्रो यस्मिन् राशौ संचरति सा एव तस्य मनुष्यस्य चन्द्रराशिः जन्मराशिर्वा कथ्यते। संसारे अस्मिन् एकोऽपि जीवः एतादृशः नास्ति यस्य राशिर्नास्ति। जीवैः ग्रहाणां गोचरवशात् शुभाशुभफलं प्राप्यते। अतः वक्तुं शक्यते यत् राश्यः एव ज्योतिषशास्त्रस्य आधारः। षष्ट्याधिकं 30 अंशात्मक क्रांतिवृत्तस्य 12 विभागाः क्रियन्ते। एकस्मिन् राशौ 30 अंशाः भवन्ति। 30 राशेः विभागः होरादि षड्वर्गेषु क्रियते। 30 राशेरर्धं होरा उच्यते। एवं एकस्याः होरायाः मानं 15 अंशं भवति। सूर्यचन्द्रयोः होरा भवति। राशेः तृतीयभागः द्रेशकाणः कथ्यते। एकस्मिन् द्रेशकाणे 10 अंशाः भवन्ति। राशेः नवमो भागः नवमांशाः कीर्तिताः। एकस्य नवमांशस्य मानं अंशत्रयं 20 कला च कथितम्। राशेर्द्वादशो भागः द्वादशांशाः कथिताः। एकस्य द्वादशांशस्य मानं अंशद्वयं 30 कला उक्तम्। राशेः पंचमो भागः त्रिशांशाः कथिताः। विषमसमराशिभेदात् त्रिशांशानाम् अंशात्मके माने अपि भेदो भवति। अनेन षड्वर्गेण सूक्ष्मफलं विचार्यते। राशि स्वरूपनिरूपणं। राशि शब्दस्य अर्थः समूहः। यथा धनस्य समूहो धनराशिः कथ्यते, तथैव नक्षत्राणां समूहो राशिरिति कथ्यते। नक्षत्राणां समूहवशात् गगनमण्डले कस्यापि विशिष्टाकृत्याः निर्माणं भवति। सा
वशिष्टाकृतिरेव तस्या संज्ञाकरणे हेतुः। यथा नक्षत्राणां समूहेन मेषाकृतिः निर्मीयते, सा आकृतिरेव मेषराशिः कथ्यते। कर्कट सिंह वृश्चिकादयोऽपि स्वनामसदृशाः स्वसंज्ञा विहिताकृतयः। मत्स्यो मीनराशेः स्वरूपम्। स्वस्मिन् स्कन्धे रिक्तघटधारी पुरुषः कुम्भः। धनुषधारी नरो अश्वजंगा धनुराशेः स्वरूपम्। मृगमुखो मकरः। तुलायुतपुरुषाः तुलाराशिः। सस्य दहना कन्या कन्याराशेः स्वरूपं भवति। एवं मेष वृष मिथुन कर्क सिंह कन्या तुला वृश्चिक धनु मकर कुंभ मीनादयाः 12 राशयः भवन्ति। एकस्य राशेर्मानं 30 वर्तते। इदमेव क्रांतिवृत्तस्य मानम् अस्ति। वृक्षं क्षेत्रं भं राशिशब्दस्य पर्यायाः सन्ति। तद्यथा ऋक्षं भवननामानि राशिक्षेत्रं भमेव च उक्तानि पूर्वमुनिभिः तुल्यार्थप्रतिपत्तये। सर्वप्रथमं भारते एव ज्योतिषशास्त्रस्य सूत्रपातो अभवत्। तदनन्तरं शास्त्रस्य अस्य विश्वस्य विविधेषु राष्ट्रेषु प्रसारो जातः। अस्य प्रमाणमस्ति विश्वस्य विविधासु भाषासु राशिसंज्ञकशब्दाः। तद्यथा विविधासु भाषासु राशिसंज्ञकशब्दाः। संस्कृतभाषायां मेषस्य कृते अजः, आंग्ले एरीज, हिंदी भाषायां मेष, फारसी भाषायां बरे, अरबी भाषायां हमल उच्यते। द्वितीया राशिः संस्कृत भाषायां वृषभा, आंग्ल भाषायां टोरस, हिंदी भाषायां वृष, फारसी भाषायां गत्व, अरबी भाषायां च सौर उच्यते। तृतीया राशिः संस्कृत भाषायां नृयुक्, आंग्ल भाषायां जैमिनी, हिंदी भाषायां मिथुन, फारसी भाषायां दोपेकर, अरबी भाषायां च बोभज उच्यते। चतुर्था राशिः संस्कृत भाषायां कर्कटः, आंग्ल भाषायां कैंसर, हिंदी भाषायां कर्क, फारसी भाषायां खरचंग, अरबी भाषायां सरतान उच्यते। पंचमः संस्कृत भाषायां हरिः, आंग्ल भाषायां लियो, हिंदी भाषायां सिंह, फारसी भाषायां शीर, अरबी भाषायां अशद उच्यते। षष्ठः संस्कृत भाषायां अंगना, आंग्ल भाषायां विर्गो, हिंदी भाषायां कन्या, फारसी भाषायां खुशे, अरबी भाषायां सोमबोल उच्यते। सप्तमः संस्कृत भाषायां तौली, आंग्ल भाषायां लिब्रा, हिंदी भाषायां तुला, फारसी भाषायां तराजू, अरबी भाषायां मीजान उच्यते। अष्टमः संस्कृत भाषायां कौर्पी, आंग्ल भाषायां स्कॉर्पियो, हिंदी भाषायां वृश्चिक, फारसी भाषायां कजदुम, अरबी भाषायां अकरब उच्यते। दशमः संस्कृत भाषायां मृगः, आंग्ल भाषायां कैप्रिकॉर्न, हिंदी भाषायां मकर, फारसी भाषायां बोझ, अरबी भाषायां यद्य उच्यते। एकादशः संस्कृत भाषायां घटः, आंग्ल भाषायां एक्वेरिस, हिंदी भाषायां कुंभ, फारसी भाषायां दुल, अरबी भाषायां दलव उच्यते। द्वादशः संस्कृत भाषायां पृथुरोमः, आंग्ल भाषायां पाइसिस, हिंदी भाषायां मीन, फारसी भाषायां माही, अरबी भाषायां च हुत उच्यते। नक्षत्र परिचयः। नाक्षरतीति नक्षत्रं बृहदाकाशे
यानी हि तेजोमयानि बिम्बानि नित्यैकेव गतिमन्ति तानि सर्वाणि नक्षत्र शब्देन व्यवह्रियन्ते। तानि च नक्षत्राणि ज्योतिषशास्त्रानुसारं 27 सन्ति। प्रत्येकस्य नक्षत्रस्य 4 पादाः निर्धारिताः सन्ति। मतान्तरेण 28तमं नक्षत्रम् अभिजितो अस्ति। उत्तराषाढानक्षत्रस्य 4th चरणः श्रवणनक्षत्रस्य च 5.2 मेलनम् अभिजितः कथ्यते। एकस्य नक्षत्रस्य मानं 13.20 कला च भवति। नक्षत्रस्य एकस्य पादस्य मानं 20 कला च भवति। 27 नक्षत्राणां मानं 6+30 भवति। राशि नक्षत्रयोः सम्बन्धः 6+30 क्रांतिवृत्तं वर्तते। तत्वृत्तं 30 द्वादश भागेषु विभक्तमस्ति। अतः 30 एव एकस्य राशिर्मानं वर्तते। नक्षत्रमण्डले नक्षत्राणां संख्या 27, राशीनां संख्या च 12 वर्तते। अतः 13.20 कला च एकस्य नक्षत्रस्य मानमस्ति। एकस्मिन् राशौ सपादनक्षत्रद्वयं भवति। प्रत्येकस्य नक्षत्रस्य 4 पादाः सन्ति। एकस्य पादस्य मानं 20 कला वर्तते। एवं एकस्मिन् राशौ नक्षत्राणां 9 पादाः भवन्ति। 30 एकस्य राशेर्मानमस्ति। तद्यथा अश्विनी भरणी कृत्तिका पादमेकं मेषः, कृत्तिकायास्त्रया पादाः, रोहिणी मृक्षिरोऽयं वृषः, मृक्षिरो अर्धम् आर्द्रा, पुनर्वसु पादत्रयं मिथुनः, पुनर्वसु पादमेकं पुष्याश्लेषान्तं कर्कः, मघ च पूर्वा फाल्गुन्युत्तर फाल्गुनी पादमेकं सिंहः, उत्तरायास्त्रया पादा, हस्तचित्रार्धं कन्या, चित्रार्धं स्वाति विशाखा पादत्रयं तुला, विशाखा पादमेकम् अनुराधा, ज्येष्ठान्तकं वृश्चिका, मूलं च पूर्वाषाढा, उत्तराषाढा पादमेकं धनु, उत्तराषाढात्रया पादा, श्रवणधनिष्ठार्धं मक्राः, धनिष्ठार्धं शतविषा, पूर्वा भाद्रपादत्रयं कुम्भाः, पूर्वा भाद्रपदापदम् एकम्, उत्तरा भाद्रपदा रेवत्यन्तं मीनाः। अनेन प्रकारेण 27 नक्षत्राणां विभागः 12 राशिषु कृतः। ग्रहपरिचयः। नवग्रहाः प्रसिद्धाः, परञ्च वराहमिहिरामतानुसारं 7 एव ग्रहाः। ते च सूर्य चंद्र मंगल बुध गुरु शुक्र शनयश्चेति। राहुकेतोः गणना वराहमिहिरेण ग्रहेषु न कृता। तन्मतानुसारम् एतो द्वावेवोपग्रहो स्तः। अतः वराहमिहिरेण कस्मिन्नपि ग्रन्थे एतयोः द्वयोः फलमपि न कथितम्। एतो द्वावेव सूर्याचन्द्रयोः भ्रमणपथयोः सम्पात बिंदु वर्तेते। राहुकेतोः स्थिति चित्रेण अनेन ज्ञायते। सर्वे ग्रहाः गगनमण्डले सूर्यस्य प्रदक्षिणां कुर्वन्ति। तेषु चन्द्रः पृथिव्याः परिक्रमां करोति। सर्वे ग्रहाः अनुशासिताः। एतेषां प्रदक्षिणा सदैव स्वकक्षायामेव भवति। तेषां कक्षाक्रमः शास्त्रेषु एवं उल्लिखितः। कक्षायां क्रमशो दिनेशतनया ज्योतिर्भाचक्राश्रिता
छायासुनो गुरुक्षमाज दिनकृन् शुक्रेन्दु पुत्रेन्दवः चित्रेण अनेन ग्रहाणां कक्षाक्रमाः ज्ञायते राशीनां ग्रहाणां च पारस्परिकसम्बन्धः सप्त एव ग्रहा ते च सूर्यचन्द्रभौमबुधगुरुशुक्रशनयः मेषादयो 12 राशयः सन्ति प्रत्येकस्य ग्रहस्य द्वाभ्यां राशिभ्यां सह सम्बन्धः भवितुं न शक्यते। ऋषयः राशिवृत्तस्य विभागद्वयं कृतवन्तः। एकस्य विभागस्य अधिपतिः सूर्य अपरस्य चन्द्रः वर्तते। स्वविभागे सूर्यसिंहराशेः अधिपति एवमेव स्वकीये विभागे चन्द्रः कर्कराशेः अधिपति। परिशिष्टानां राशीनां स्वामित्वं सूर्यचन्द्राभ्याम् अन्येभ्यः ग्रहेभ्यः प्रदत्तं। तद्यथा 12 मण्डलभग्नं तस्यार्धे सिंहतो रविर्नाथः कर्कटकात् प्रतिलोमं शशि तथान्ये अपि तत्स्थानात्। सिंहस्य अधिपतिर्भानुश्चन्द्रः कर्कटेश्वरः मेषवृश्चिक्योर्भौमः कन्या मिथुनयोर्बुधः धनुर्मीनयो देवेज्यः शुक्रो वृषतुलेश्वरः शनिर्मकरकुम्भेशः इत्येते राशिनायकाः। अनेन प्रकारेण कर्कम् आरभ्य कुम्भं यावत् चन्द्रस्य अधिकारः तथा च सिंहम् आरभ्य मकरपर्यन्तं सूर्यस्य अधिकारः वर्तते। अतएव ग्रहेषु सूर्यचन्द्रो राजानो वर्तेते। अतः सूर्यक्षेत्रे कन्यायाः चन्द्रक्षेत्रे मिथुनस्य च अधिपति बुधः कथितः। उभयोः क्षेत्रे अग्रिमराशयोः स्वामित्वं मंत्री शुक्रस्य पार्श्वे अस्ति। अतः सूर्यक्षेत्रे तुलायाः चन्द्रक्षेत्रे च वृषस्य स्वामी शुक्रो अस्ति। तदनन्तरं सूर्यक्षेत्रे वृश्चिकराशेः चन्द्रक्षेत्रे मेषराशेः च स्वामित्वं सेनापतेः भौमस्य पार्श्वे अस्ति। तदनन्तरं सूर्यस्य अधिकारक्षेत्रे धनुराशेः चन्द्रस्य अधिकारक्षेत्रे च मीनराशेरधिपतिः सचिवः बृहस्पतिः अस्ति। अन्तिमे सूर्यक्षेत्रे मकरस्य चन्द्रक्षेत्रे कुम्भस्य च स्वामित्वं भृत्या शनेः पार्श्वे अस्ति। अनेन प्रकारेण मेषादीनां 12 राशीनां स्वामित्वं सूर्यादीनां 7 ग्रहाणां पार्श्वे अस्ति। मेषादीनां राशीनां स्वामिनः क्रमशः कुज शुक्र बुध चंद्र सूर्य बुध शुक्र भौम गुरु शनि गुरुवादयाः सन्ति। राशीष बोधकचक्रमिदं स्वामिनश्च मेषः मेषराशेः अधिपति कुजः वृषस्य अधिपति शुक्रः मिथुनस्य अधिपति बुधः कर्कस्य अधिपति चन्द्रः सिंहस्य अधिपति सूर्यः कन्यायाः अधिपति बुधः तुलायाः अधिपति शुक्रः वृश्चिकस्य अधिपति कुजः धनुराशेरधिपति गुरुः मकरस्य अधिपति शनिः कुम्भस्य अधिपति शनिः मीनस्य अधिपति बृहस्पतिः वर्तते। नवमांशेष ज्ञानम् एकस्मिन् राशौ 30 अंशाः भवन्ति। राशेर्नवमः भागः नवमांशः कथ्यते। नवमांशज्ञानाय प्रत्येकस्य राशेः 9 खण्डानि क्रियन्ते। प्रत्येकस्य नवमांशस्य मानम् अंशत्रयं 20 कला च वर्तते। 16 वर्गेषु नवमांशस्य महत्त्वं सर्वाधिकम् अस्ति। एकस्मिन् राशौ प्रथमः नवमांशः शून्याद् अंशत्रयं 20 कलां च यावत् भवति। द्वितीयो नवमांशः अंशत्रयं 20 कलातः 6 अंशाः 40 कलां यावत् भवति। तृतीयो नवमांशः
षड् अंशा चत्वारिंशत् कलाता 10 अंशं यावत् भवति। एवमेव अग्रे अपि नवमांशाः ज्ञातव्याः। धनुर्मेष सिंहराशीनां प्रथमो नवमांशः मेषस्य भवति। उक्तराशीनां प्रथमो नवमांशः मेषस्य, द्वितीयो वृषस्य, तृतीयो मिथुनस्य, एवं धनुरन्ता नवनवमांशाः ज्ञातव्याः। तेषाम् अधिपाश्च नवमांशेषा उच्यन्ते। वृष कन्या मृगाणां च मकराद्या नवनवमांशाः भवन्ति। मिथुन तुला कुम्भानां च तुलाद्या नवमांशाः नव ज्ञातव्या। कर्की वृश्चिक मीनानां कर्काद्याः नवमांशाः भवन्तीति उक्तं च। मेषा नवांशकानाम् अजमकरतुलाकुलीराद्याः। उदाहरणं यथा कस्यापि जन्मलग्ने सूर्यस्पष्टं, सप्तराशि 20 दशकला 8 विकला च वर्तते। अनेन ज्ञायते यत् सूर्यः वृश्चिकराशेः 20 अंशे 10म्यां कलायाम् 8म्यां विकलायां च वर्तते। एकस्य नवमांशस्य मानम् अंशत्रयं 20 कला च भवति। अतः 20 अंशमारभ्य 23 अंश 20 कलां च यावत् सप्तमः नवमांशः अस्ति। वृश्चिकराशौ प्रथमः नवमांशः कर्कस्य भवति। कर्कात् गणनां कुर्मश्चेत् सप्तमो नवमांशः मकरस्य प्राप्यते। अतः सूर्य मकरनवमांशे अस्ति। मकरस्य स्वामी शनिरस्ति। अतः सूर्य शनेः नवमांशे वर्तते। वर्गोत्तम नवमांशः एकस्मिन् राशौ यदा तस्य राशेरेव नवमांशो भवेत् सः वर्गोत्तम नवमांशः कथ्यते। यथा मेषराशौ शून्याद् आरभ्य अंशत्रयं 20 कलां यावत् मेषस्य नवमांशो भवति। अतः प्रथमः मेषनवमांशः वर्गोत्तमः नवमांशः कथ्यते। वृषराशौ 13 अंश 20 कलाताः 16 अंश 40 कलां यावत् पंचमो नवमांशः वृषस्य भवति। अतः पंचमोऽयं वृषनवमांशः वर्गोत्तमः कथ्यते। मिथुनराशौ 26 अंश 40 कलाताः 30 अंशं यावत् नवमो नवमांशः मिथुनस्य भवति। अतः नवमोऽयं मिथुननवमांशः वर्गोत्तमनवमांशः कथ्यते। एवमपि वक्तुं शक्यते यत् चरराशौ अर्थात् मेष कर्क तुला मकर राशौ प्रथमो नवमांशाः वर्गोत्तम संज्ञकाः। स्थिरराशौ वृष सिंह वृश्चिक कुंभ राशौ च मध्यम नवमांशकाः अर्थात् पंचमः नवमांशः वर्गोत्तमः। द्विस्वभाव राशौ अर्थात् मिथुन कन्या धनु मीन राशौ च नवमो नवमांशः वर्गोत्तमः इति। वर्गोत्तम नवमांशाः शुभफलदायकाः भवति। जन्मलग्ने प्रश्नलग्ने वा कोऽपि ग्रहः वर्गोत्तम नवमांशे भवेच्चेत् शुभफलदायकाः भवति। तद् यथा वर्गोत्तमाश्चरगृहादिषु पूर्वमध्यापर्यन्तता शुभफला नवभागसंज्ञा। उदाहरणं यथा नवमांशस्य महत्त्वं षड्वर्गेषु सर्वाधिकं वर्तते। यदि जन्मकुण्डल्यां कोऽपि ग्रहः स्वनीचराशौ भूत्वा अशुभफलदायको अस्ति, पुनः सा एव ग्रहः यदि नवमांशकुण्डल्यां स्वोच्चराशौ वर्तते, तदा तस्या ग्रहस्य अशुभफले न्यूनत्वं दृश्यते। एवमेव यदि कोऽपि ग्रहः जन्मकुण्डल्यां शुभस्थितो वर्तते, परञ्च नवमांशकुण्डल्यां सा ग्रहः स्वनीचराशौ अस्ति, तदा तस्या शुभफले अपि न्यूनत्वम् आयाति।
अतः नवमांशं विचार्य एव शुभाशुभफलं वक्तव्यं। द्वादशांश ज्ञानम् एकस्य राशेर्नवमो भागः यथा नवमांशः कथ्यते तथैव एकस्य राशेः द्वादशो भागः द्वादशांशः कथ्यते। राशेर्मानं 30 अंशो भवति। राशेः समान द्वादश भागाः क्रियन्ते चेत् अंशद्वयं 30 कला एकस्य द्वादशांशस्य मानं लभते। प्रत्येकस्मिन् राशौ प्रथमो द्वादशांशः तस्य एव राशेर्भवति। यथा मेषराशौ प्रथमः द्वादशांशः मेषस्य, द्वितीयः वृषस्य, तृतीयः मिथुनस्य भवति। एवं मेषराशौ मेषम् आरभ्य मीनान्ताः द्वादशांशाः भवन्ति। एवं विचारणीय राशिमारभ्य द्वादशांशाधिपतयः भवन्ति। यस्य राशेर्द्वादशांशो भवति तस्य राशिश एव द्वादशांशेषः कथ्यते। तद् यथा स्वगृहाद् द्वादश भागा अर्थात द्वादशांशाः स्वराशिताः गण्यते। उदाहरणं यथा सूर्यः स्पष्टः वृश्चिकराशेः 20 अंशे दशम्यां कलायाम् अष्टम्यां विकलायां च वर्तते। एकस्य द्वादशांशस्य मानं 2.5 अंशात्मकं भवति। 20 आरभ्य 22 पर्यन्तं नवमः द्वादशांशः भवति। वृश्चिकराशौ नवमः द्वादशांशः कर्कस्य भवति। अतः कर्काधिपतिः चन्द्र एव द्वादशांशेषः वर्तते। सूर्यः चन्द्रस्य द्वादशांशे वर्तते। द्रेशकाणज्ञानम् एकस्य राशेः भागत्रयं विधीयते। एकः भागः द्रेशकानाः उच्यते। एकस्मिन् राशौ 3 द्रेशकानाः भवन्ति। एकस्य राशेर्मानं 30 अंशः भवति। अस्य मानस्य भागत्रयं कृत्वा एकस्य द्रेशकाणस्य मानं लभते। 10 अंशः द्रेशकाणस्य मानं वर्तते। एकस्मिन् राशौ 0 आरभ्य 10 अंशं यावत् प्रथमः द्रेशकाणः, 11 अंशादारभ्य 20 अंशपर्यन्तं द्वितीयः द्रेशकाणः, 21 अंशम् आरभ्य 30 अंशपर्यन्तं तृतीयः द्रेशकाणः भवति। एकस्मिन् राशौ 3 द्रेशकाणः प्रत्येकं क्रमशः प्रथम पंचम नवमेषाणां भवति। यथोक्तं द्रेशकाणाः प्रथम पंच नवपानां। कस्मिन्नपि राशौ प्रथमो द्रेशकाणाः 0 आरभ्य 10 अंशपर्यन्तं स्वस्य भवति। 10 अंशादारभ्य 20 अंशपर्यन्तं द्वितीया द्रेशकाणाः तस्मात् पंचम राशिशस्य भवति। 20 अंशादारभ्य 30 अंशपर्यन्तं तृतीयः द्रेशकाणः नवम राशिशस्य कथितः। यथा मेषराशौ प्रथमो द्रेशकाणः 0 अंशम् आरभ्य 10 अंशपर्यन्तं मेषपतेः भौमस्य, ततः परं 20 भागपर्यन्तं मेषात् पंचमस्य सिंहस्य अधिपतेः सूर्यस्य, ततः परं अन्तं यावन् मेषान् नवमस्य धनुराशेरधिपते गुरोः द्रेशकाणः। एवमेव सर्वत्र ज्ञातव्यम्। उदाहरणं कस्यापि जन्मलग्ने सूर्यः स्पष्टं, सूर्यः वृश्चिकराशे 20 अंशे दशम्यां कलायाम् अष्टम्यां विकलायां च वर्तते। 20 अंशम् आरभ्य 30 अंशपर्यन्तं तृतीयो द्रेशकाणः भवति। वृश्चिकराशौ तृतीयः द्रेशकाणः कर्कस्य वर्तते। अतः द्रेशकाणेशः चन्द्रः, अतः सूर्यः चन्द्रस्य द्रेशकाणे वर्तते। द्रेशकान् चक्रेण अनेन राशिषु द्रेशकाणाः द्रेशकाणेशः च ज्ञायन्ते। होराज्ञानम् राशेरर्धं होरा उच्यते। एकस्य राशेर्मानं 30 अंशो भवति। तस्यार्धं
पंचदश अंशाः भवति। एवं एकस्मिन् राशौ द्वे होरे भवत तत्र एका होरा पंचदश अंशमिता विषमराशो दिनकर शशिनो होराः अर्थात मेष मिथुन सिंह तुला धनु कुंभ राशीनां शून्यम अंशाद आरभ्य पंचदश अंशं यावद् सूर्यस्य पंचदश अंशम् आरभ्य त्रिंशद् अंशं यावत् चंद्रस्य होरा भवति। समराशो इंदु मार्तंड होरे अर्थात वृष कर्क कन्या वृश्चिक मकर मीन राशीनां शून्यमंशाद आरभ्य पंचदश अंश पर्यन्तं चंद्रस्य होरा पंचदश अंशाद आरभ्य त्रिंशत् अंश पर्यन्तं सूर्यस्य होरा भवति। यथोक्तं होरे विषमेऽर्केन्द्वो समराशो चंद्र तीक्ष्णांशवो। होरावर्गे सूर्याचंद्रयोः प्राधान्यम्। अस्य कारणं किं? ग्रहेषु सूर्यः अग्ने द्योतकः चंद्रश्च सोमस्य द्योतकः। यतो हि सूर्यः अग्निवत् उष्णः चंद्रः सोमवत् शीतलश्च वर्तते। कथितं च अग्निसोमात्मकं जगत् अस्य संसारस्य आधारोऽपि एष एव। अग्निसोमयोः प्राधान्यत्वादेव होरावर्गे सूर्यचंद्रयोः ग्रहणं कृतम्। उदाहरणं यथा सूर्य वृश्चिकराशौ वर्तते। वृश्चिकराशेः विंशे अंशे दशम्यां कलायाम् अष्टम्यां विकलायां च सूर्य वर्तते। वृश्चिकराशिः समराशिरस्ति। वृश्चिकराशौ शून्याद् पंचदश अंशपर्यन्तं चंद्रस्य होरा तथा च पंचदश अंशम् आरभ्य त्रिंशद् अंशपर्यन्तं सूर्यस्य होरा कथिता। सूर्य वृश्चिकराशौ विंशे अंशे वर्तते अतः द्वितीयायां होरायाम् अस्ति। वृश्चिकराशौ द्वितीया होरा सिंहस्य यस्य स्वामी सूर्य वर्तते अतः सूर्य स्वहोरायाम् अस्ति। त्रिशांश ज्ञानं त्रिंशत्तमो भागः त्रिशांशः भवेत् परन्तु वरामिहिरादारभ्य इदानीं यावत् त्रिशांश शब्दस्य प्रयोगस्तु भवति परञ्च तस्य स्थाने पंचमांश एव व्यवह्रियते। एकस्या राश्याः पंचमांशः अपि षड् अंशात्मको भवति परञ्च अत्रापि समविषमराशिभेदेन पंचमांशोऽपि पंच सप्त अष्ट पंच पंच तथा च पंच पंच अष्ट सप्त पंच अंशेषु विभक्तः। तदनुसारं विषमराशौ अर्थात मेष मिथुन सिंह तुला धनु कुंभ राशिषु कुजादयाः ग्रहाः पंचादीनां भागानाम् अधिपतयः भवन्ति। तदनुसारं पंचभागाः कुजस्य भवन्ति। तदग्रिमः पंचभागा रविजस्य अर्थात शनेः वर्तन्ते। ततः अष्टो भागः जीवस्य ततः सप्तभागा बुधस्य ततः पंचभागा शुक्रस्य भवन्ति। इमे त्रिशांशेषाः कथयन्ते। समराशिषु वृष कर्क कन्या वृश्चिक मकर मीन राशिषु विपरीतरीत्या त्रिशांशपाः भवन्ति। तत्रादौ पंच शुक्रस्य ततः परं सप्त बुधस्य ततः परं अष्टो जीवस्य ततः परं पंच शनेः ततः परं पंच भौमस्य अंशाः कथिताः। तद्यथा कुजयम जीवज्ञासिता पंचेन्द्रिय वसु मुनीन्द्रियांशानां विषमेषु समरक्षेषु क्रमेण त्रिशांशपाः कल्प्या। उदाहरणं यथा सूर्य जन्मकुंडल्यां वृश्चिक राशे विंशे अंशे दशम्यां कलायां अष्टम्यां विकलायां च वर्तते। वृश्चिक राशेः गणना समराशिषु क्रियते। समराशो विंशत्यंशपर्यन्तं बृहस्पते त्रिशांशः भवति। तदग्रे पंचविंशत्यंशपर्यन्तं शनेः त्रिशांशः कथितः। एवं सूर्यः शनेः त्रिशांशे वर्तते। षड्वर्गसंज्ञा गृहोराद्रेष्काना नवभागो द्वादशांशकस्त्रिंशा वर्गा प्रत्येतवयो ग्रहस्य यो यस्या निर्दिष्टाः। अनेन प्रकारेण लग्न होरा द्रेषकान् नवमांश द्वादशांश त्रिशांशाश्चेति षड्वर्गाः निरूपिताः।
अमी षड्वर्गाः शुभकर्मसु शस्यन्ते। वस्तुतस्तु सूर्यादीनां सप्तग्रहाणां षड्वर्गाः भवितुं न अर्हन्ति, यतो हि सूर्यचन्द्रयोः तृषांशवर्गो न भवति। एवमेव भौमादीनां पञ्चताराग्रहाणां होरावर्गो न भवति। पंचवर्गास्तु सर्वेषां ग्रहाणां भवन्ति। पाराशरस्मृत्यानुसारं गुरुरविभौमाः सूर्याहोरायाः चन्द्रशुक्रशनयश्च चन्द्रहोरायाः फलं ददति। बुधाः समराशो स्याच्चेत् चन्द्रहोरायाः, विषमराशो स्याच्चेत् सूर्यहोरायाः फलं ददाति। तृषांशवर्गे भौमवत् सूर्यस्य शुक्रवत् चन्द्रस्य च फलं वर्णितम्। यदि कस्यापि ग्रहस्य षड्वर्गेषु त्रयः स्ववर्गाः भवन्ति तदा तस्य संज्ञा उत्तमा। चतुर्णां वर्गाणामेक्यं गोपुरसंज्ञकं, पञ्चवर्गाणामेक्यं सिंहासनसंज्ञकं, षण्णां वर्गाणामेक्यं पारावतांशकसंज्ञकं च भवति। वर्गद्वयमेक्यं पारिजातं कथ्यते। तद्यथा उत्तमं तु त्रिवर्गेक्यं, चतुर्वर्गं तु गोपुरं, वर्गपञ्चक संयोगं सिंहासनम् उच्यते। वर्गद्वयं पारिजातं, षण्णां पारावतांशकाः। इदानीं विषयसंग्रहः। ज्योतिषशास्त्रस्य आधारः राशि नक्षत्र ग्रहादयश्च। अतः पाठ्यांशेऽस्मिन् सर्वप्रथमं राशिपरिचयः, ग्रहपरिचयः, नक्षत्रपरिचयः च प्रदत्ता। राशिनक्षत्रयोः पारस्परिकसम्बन्धाः प्रतिपादिता। राशीनां ग्रहाणां च पारस्परिकसम्बन्धाः निरूपिताः। ज्योतिषशास्त्रे प्रवेशाय सर्वप्रथमं राशीनां ग्रहाणां नक्षत्राणां च ज्ञानम्, एतेषां पारस्परिकसम्बन्धज्ञानं परमावश्यकं वर्तते। अतः पाठ्यांशेऽस्मिन् एतत् सर्वं निरूपितम्। तदनन्तरं षड्वर्गाः निरूपिता। नवमांशज्ञानं, वर्गोत्तमनवमांशज्ञानं, होराज्ञानं, द्रेशकानज्ञानं, द्वादशांशज्ञानं, त्रिशांशज्ञानं च अस्मिन् पाठ्यांशे मया निरूपिताः। षड्वर्गाणां साधनविधि सोदाहरणं सचक्रम् अत्र प्रतिपादितम्। धन्यवादाः। नमस्कारः।